ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अस्माकं सह कुटुम्बानां सबन्धुवर्गाणां सर्वेषां क्षेमस्थैर्य वीर्य विजय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं लोकक्षेमार्थं सकलाभीष्टफलसिद्ध्यर्थं श्री विष्णु सहस्रनाम पारायणं करिष्ये। I, Sri Vidya, residing at Coimbatore, will be taking Sri Vishnu Sahasranamam forward to the future generations. I will seek God's blessing before I start my day. I will hold my parents and gurus in the highest esteem and treat them as God. I will let elders be by my guide and respect all the women as I would my mother. I will strive for purity of heart, soul, and the environment. I will hold the honor of my motherland and strive for harmony. I will be a guardian of my family, social, and cultural heritage. With this pledge, I start my chanting. God bless me, help me, guide me. Mahalakshmi Ashtakam. Namastestu Mahamaye Shri Pide Shurapujite Shankha Chakra Gada Haste Mahalakshmi Namostute. Namaste Garudarude Kolasura Bhayangari Sarva Papa Hare Devi Mahalakshmi Namostute. Sarvagne Sarvavarade Sarva Dushta Bhayangari Sarva Dukkha Hare Devi Mahalakshmi Namostute. Siddhi Putti Prade Devi Bhukti Mukti Pradayini Mantramute Sada Devi Mahalakshmi Namostute. Atyantarahite Devi Atyasakti Maheshwari Yogagne Yoga Sampute Mahalakshmi Namostute. Sthula Sushma Maharautre Mahashakti Mahodare Mahapapa Hare Devi Mahalakshmi Namostute. Padma Namostute. Svedambaradare Devi Nalalancara Bhushite Jagastite Jaganmatha Mahalakshmi Namostute. Mahalakshmi Ashtagam Stotram Yah Padet Bhaktimandaraha Sarva Siddhim Avapnoti Rajyam Prapnoti Sarvada Yeha Kale Pade Shanam Trikalam Yah Padet Nityam Dhanandanya Samanvitah Trikalam Yah Padet Nityam Mahashatru Vinashanam Mahalakshmi Pave Nityam Prasanna Varada Shubha. Idi Shri Mahalakshmi Ashtagam Sampurnam. Om अथ श्री विष्णु सहस्रनाम स्तोत्रम्। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुगतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदेकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं व्याप्येकं परायणम्। स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवन्दनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो दिगतमो मतः। यद्भक्त्या पुण्डरीकाक्षं सदैव चिन्नरसता। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं। दैवतं देवतानां च भूतानां यो ययः पिता। यतः सर्वाणि भूतानि भवन्त्यानि युगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि कौनानि विद्याधानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूदये। ऋषिर्नाम्नां सहस्रं य वेदो व्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकिनन्दनः त्रिसामा हृदयं तस्य शान्तयर्थे वियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरुदिबीजं देवकी नन्दनः शक्तिः उद्भवकः शोभनो देवहिति परमो मन्त्रः। शङ्खभृद्नन्दकी शक्तीति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरश्योपीति नेत्रं विसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः तुदस्तुतस्तुतस्कालहिति दिग्बन्धः श्रीविश्वरूप इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं श्रीरोदन्वत्प्रदेशे सुधिमिनिविलसत्सैकते मौक्तिकानां मालाल्लुप्तास्नस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरसितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुण्याद्रिगदासङ्गपाणिर्मुकुन्दः उत्पादौ यस्य नाभिर्यदसुरनरचन्द्रसूर्यौसनेत्रे कर्णावासा शिरोधौर्यर्मुखमभिलग्नो यस्य वाग्देयमब्धिः अन्धस्थं यस्य विश्वं सुरनरकगुपो भोगि गन्धर्वदैत्यैः चित्रं रं रं यदेतं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसत्त्वं वेगवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भाषिताङ्गं पुण्योपेदं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमस्तमस्तभूतानाम् आदिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ससङ्गचक्रं सकिरीटकुण्डलं सवीतवस्त्रं सरसीरुहेषणं सकारवक्षस्थलसोऽपि कौस्तुभं नमामि विष्णुं सरसा सुदुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसिनमम्बुदस्याम मायदाक्षामलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भानु भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानु स्थानुर्भूतादीनिधिरव्यः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिकगुब्धाम पवित्रं मङ्गलं परम्। ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरारक्षकृतज्ञ कृतिरात्मवान् पुरेशः शरणं शर्म विश्वरेता प्रजाभवः अघः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धिः सर्वादिरुच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिःसृतः वसुर्वसुमना सत्यः समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्म वृषाकृतिः रुद्रो बहुशिरा भभृ विश्वयोनिषु शिश्रवाः अमृतः शाश्वतस्थानु परारोहो महातपाः सर्वगः सर्वविद्वानो विश्वक्तेनो जनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेदवित् कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दर्श चतुर्बुधः प्राजिष्णुर्बोधनं भोक्ता सहिष्णुर्जगदाधितः अनको विजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघ अधीन्द्रसङ्गरः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृत् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविताम्पतिः मरीचिर्दमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभशुकपः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्ताता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यसत्यपराक्रमः निमिषो निमिषस्रक्वी वासस्पतिरुदारधीः अग्रणी क्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रभात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अगः संवर्तहो वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतिः साधुर्जष्णुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्यसिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्तनो वर्तमानस्य विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिबिविष्टप्रकाशनः ओजस्तेजो दुधिधरः प्रकाशात्मा प्रदापनः रुद्रस्पष्टाक्षरो मन्त्र चन्द्रांशुर्भास्करत्युरिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्य भवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् नन्दजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नगुशो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणधो वासवानुजः अपानिद्रधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दधरो दुर्योधनो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरश्चौरिजनेश्वरः अनुकूलश्च तावत्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महद्भिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिं जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानयो ध्रुवः परद्भिः परमस्पष्टस्तुष्टः पुष्टः सुभेक्षणः आमो विरामो विरलो मार्गो नयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविनुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणः पृथुः हिरण्यगर्भशत्रुघ्नो वाप्तो वायुरदक्षतः ऋतुः कालः परमेशी परिग्रहः उग्रसंवत्सरो दर्शो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्धोऽनर्थो महाकोशो महापोपो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयुगो महामः नक्षत्रिणेमि नक्षत्री शमः क्षमः समिघनः यज्ञ महेज्ञ खलु सत्यं सदां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सूर्यदस्मुखः सुहर्ष स्वदः मनोहरो जदक्रोधो वीरबाहुविचारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमिस्तत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपिन्दो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुसत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दो सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः शुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसप्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिविः सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् सन्न्यासकुत्समः निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदश्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकुच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वच्छस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वदक्षचक्षुरणीसः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रत्युम्नो मितविक्रमः कालनेमिनिहा वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामफालः कामी कान्तकृता कृतागमः अनिर्देशवभुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्महृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मि ब्रह्मण्यो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञ महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरणामयः मनोवजस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोता पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तक्षदमूर्तिः सदाननः एको नैकः सवक्प्रत्यं यत्यत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषयशून्यो धृताशीरलच्छला अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजो वृषोद्युतितरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गस्तुवन्तु स्तुन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताङ्गमः उद्भवः सुन्दरः सन्दोष रत्ननाभः सुलोचनः अर्को वाजस्सनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरः महाहृदो महागर्तो महाभूतो महानिधिः। ஸ்வர்ணபிந்து இல்ல அந்த இது எனக்கு போட்டிருக்குது 86 93 எனக்கு போட்டிருக்கு. ஸ்வர்ணபிந்து ரக்ஷோபிய சர்வவாகீஸ்வரேஸ்வரக மகாகிருதோ மகாகிருத்தோ மகாபூதோ மகாநிதிகி குமுத குந்தர குந்த பர்ஜன்யோ பாவனோ நிலக அமிர்தாசோ அமிர்தவபு சர்வஜ சர்வதோ முகக சுலப சுவர்த சித்த சத்ருஜித் சத்ருதாபனக நிக்ரதோ தும்பரோ ஸ்வத்வ சாணுராந்தர் நிஷூதனக சகஸ்ராச்சி சப்தஜிக்வ சப்தைதா சப்தவாகனக அமூர்த்திரணகோ சிந்தியோ பயகிருத்பயநாசனக அனிர்பிருகஸ்துஜஸ்தூலோ குணப்ருநிர்குணோ மகான் அமிர்தஸ்துதுரஸ்வாஸ்ய பிராக்வம்சோ வம்சவர்தனக பராபிருத்கதிதோ யோகி யோகி ச சர்வகாமதக ஆசிரமஸ்ராமணக்ஷாமஸ் சுபர்ணோ வாயுவாகனக தனுர்தனோ தனுர்வேதோ தண்டோ தைமிதாதமக அப்ராஜி சர்வசகோ நியந்தோ நியமோ யமக சத்வவான் சாத்விக சத்ய சத்ய தர்ம பராயணக அபிப்ராயர் பிரியார்கூர்க பிரேகிருத் பிரீதிவர்தனக. विहाय सगतिर्ज्योतिः सुरुचिर् कुदभिक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुक्भुक्ता सुखतो नैगजोऽग्रजः अनिर्भिन्नः सदामर्षि लोकातिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रम योर्जित शासनः शब्दादिगः शब्दसगः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरगारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीर्जितमन्योर्भयापहः चतुरश्रो कपीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पबाह बाह सप्रजागरः ऊर्ध्वहस्तत्पदाचार प्राणदः प्राणवपनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः भूभुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा सितीशः पापनाशनः शङ्खबृन्नन्तकीचक्री शार्ङ्गधन्वागताधरः प्रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गतीशाङ्गी शङ्खी चक्री च नन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गतीशाङ्गी शङ्खी चक्री च नन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गतीशाङ्गी शङ्खी चक्री च नन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयान् नित्यं यश्चाभिपरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजा भक्तिमान् य सदोत्थाय सुचित्तत्कदमानसः सहस्रं वासुदेवस्य नाम्नां मेदत्प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवन्त्यरोगो युतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बद्धो मुच्येद बन्धनात् भयान्मुच्येद पीदस्तु मुच्येदातापन्न आपदः दुर्गाण्यतितरस्यासु पुरुषः पुरुषोत्तमं सुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मथ्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यादि ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमदीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मसुक्षुतः शान्ति श्रीश्रुतिस्मृतिकीर्तिभिः। न क्रोधो न च माचर्यं न लोभो न शुभामदिः भवन्ति कृतपुण्यानां भक्तानां। पुरुषोत्तमे तौ सचन्द्रकनक्षत्राघं दिशो भूर्मत्युहोदतिः। वासुदेवस्य वीरेण विधृतानि महात्मनः असुरासुरगन्धर्वं सयक्षोरकराक्षसं जगत्वसे वर्तते तं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिसत्त्वं ते फलकृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं। योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुक्खव्ययः। इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितं पठेत्ययिचेत् पुरुषश्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रमुमव्ययं भजन्ति ये पुष्कराक्षं न देयान्ति पराभवं न देयान्ति पराभवं। ॐ नमः इति। अर्जुन उवाच पद्मभद्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्रादा भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽघमेघेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय। ॐ नम इति। व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते। ॐ नम इति। पार्वत उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नम इति। ब्रह्मोवाच नमोऽस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। श्री सहस्रकोटि युगधारिणे ॐ नम इति। सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानिधिर्मदिर्मम। श्री भगवान् उवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युभाषते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय सदुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। आर्ता विषण्णा शिथिलाश्रभीता घोरेषु सव्यादिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखाः सुखिनो भवन्तु। आर्ता विषण्णा शिथिलाक्षभीता घोरेषु सव्यादिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्री विष्णु सहस्रनाम स्तोत्रं सम्पूर्णम्। यदक्षर पदभ्रष्टं मार्ताहीनं तु यस्तवेत् तत्सर्वं संयदां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि साधिरिक्तानि समस्व पुरुषोत्तम। अन्यदा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन रक्ष रक्ष जनार्दन रक्ष रक्ष जनार्दन। सर्वं श्रीकृष्णार्पणमस्तु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु।